నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. శనివారం రోజు నవగ్రహ దోషాలు మరియు భూత ప్రేత పిశాచ బాధలు, శత్రు బాధలన్నీ తొలగిపోవాలంటే ఆంజనేయ స్వామి యొక్క ఆరాధన చేస్తే విశేషమైన ఫలితం కలుగుతుంది. ఈ శనివారం రోజు ఆంజనేయ స్వామి యొక్క శక్తివంతమైన స్తోత్రాన్ని పఠిద్దాం. ఈ స్తోత్రం ద్వారా భూత ప్రేత పిశాచ బాధలు, శత్రు బాధలన్నీ తొలగిపోతాయి. ఈ స్తోత్రాన్ని శనివారం రోజు ఆంజనేయ స్వామి ఆలయంలో కూర్చొని స్తోత్రాన్ని పఠిస్తే నవగ్రహ దోషాలన్నీ తొలగిపోతాయి. మరియు శత్రు బాధలు, భూత ప్రేత పిశాచ బాధలన్నీ తొలగిపోతాయి. అంతటి శక్తివంతమైన ఈ స్తోత్రాన్ని పఠించి ఆంజనేయ స్వామి యొక్క అనుగ్రహానికి పాత్రవ్వండి. హనుమాన్ స్తోత్రం. सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तुते। आदिव्याधिमहामारे ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने संसारसागरावर्तागतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना। या इदं हनुमान् स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवे लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम्। सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तुते। आदिव्याधिमहामारे ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने संसारसागरावर्तागतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना। या इदं हनुमान् स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवे लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम्। सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तुते। आदिव्याधिमहामारे ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने संसारसागरावर्तागतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना। या इदं हनुमान् स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च संग्रामे विजयी भवे लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम्। सीतावियुक्ते श्रीरामे शोकदुःखभयापः तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तुते। आदिव्याधिमहामारे ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने
संसारसागरावर्तगतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना या इदं हनुमान्स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च सङ्ग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम् सीतावियुक्ते श्रीरामे शोकदुःखभयापहा तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने संसारसागरावर्तगतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना या इदं हनुमान्स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च सङ्ग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम् सीतावियुक्ते श्रीरामे शोकदुःखभयापहा तापत्रयाग्निसंहारे आञ्जनेया नमोऽस्तु ते आदिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहार्त्यदैत्यानां रामप्रियहितात्मने संसारसागरावर्तगतविश्रान्तचेतसा शरणागतसञ्जीवी सौमित्री प्राणरक्षका सुचरित्रा सदानन्दा सर्वदा भक्तवत्सला सुरद्विषां सुसंसारे सुग्रीवानन्दवर्धना या इदं हनुमान्स्तोत्रं पठेन्नित्यं नरोत्तमा सिद्ध्यन्ति सर्वकार्याणि धनधान्यसमृद्धया मृत्युदारिद्र्यनाशं च सङ्ग्रामे विजयी भवेत् लाभं च राजवश्यं च सत्यं पावनकीर्तनं परं मन्त्रं परं तन्त्रं परयन्त्रं निवारयेत् परविद्याविनाशं च ह्यात्ममन्त्रशरक्षकम्